सत्यराधः भगे मान्दियमुदवदन्नः भग प्रणोदनय गोभिरश्वैः भग प्रनृभिन्द्रवन्तस्याम उतेदानीं भगवन्तस्याम उत प्रपित्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्याम् वयं देवानागुं सुमतौस्याम भग एव भगवागुमस्तु देवाः तेन वयं भगवन्तस्याम तन्त्वा भग सर्वयुज्यो हवीमि स नो भगपुर एता भवेह समध्वरा योषसो नमन्ता दधिक्रावे वसुजये पदाय अर्वाचीनं वसुविदं भगन्नः रथमिवाश्वावाजिना वहन्तो अश्वावतीर्गोमतीर्न उषासः वीरवतीः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रवीणाः योऽयं पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगुं सन्तमता भागं च कीर्षति यो भागमग्ने तं कुरु मामग्ने भागिनं कुरु भाग्यदेवतायै नमो नमः ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचरीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वां पोश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनो नाम प्रतनाजितकुं सहमानमुग्रमग्निगुं हुवेम परमात्सदस्थात् स नः परषदति दुर्गाणि विश्वाक्षामद्देव अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होतानुव्यश्च दत्सि स्वाञ्चा आग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्त्वां गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसा नो वैष्णवीन् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् या देवी सर्वभूतेषु मात्ररूपेण संस्थिता नमस्तस्यै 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 नमो नमः जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते ज्ञानिनामपि चेतांसि देवी भगवती सा भलादाकृष्य मोहाज्ञा महामाया प्रयच्छति ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमः शान्ताय दिव्याय सत्यधर्मस्वरूपिणे स्वानन्दामृततृप्ताय श्रीधराय नमो नमः नमः शान्ताय दिव्याय सत्यधर्मस्वरूपिणे स्वानन्दामृततृप्ताय श्रीधराय नमो नमः।